नैवापि तत्त्वतो भक्तिः नैवापि तत्त्वतो भक्तिः नैवापि तत्त्वतो भक्तिः परमानन्दप्रापणं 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 नापि त्रिविधतापानां नापि त्रिविधतापानां नापि त्रिविधतापानां नाशो ब्रह्मगुरुं विना नाशो ब्रह्मगुरुं विना नाशो ब्रह्मगुरुं विना नैवापि तत्त्वतो भक्तिः परमानन्दप्रापणम् नापि त्रिविधतापानां नाशो ब्रह्मगुरुं विना नैवापि तत्त्वतो भक्तिः परमानन्दप्रापणम् नापि त्रिविधतापानां नाशो ब्रह्मगुरुं विना नैवापि तत्त्वतो भक्तिः परमानन्दप्रापणम् नापि त्रिविधतापानां नाशो ब्रह्मगुरुं विना